प्रियाय नमः। पीठात्मनो रघुनाथाय योगपीठाय नमो नमः। सुरपते मध्यां महाबलानमिकाभ्यां स्वाहा कनिष्ठाभ्यां ओम नमो विष्णुवे सुरपते महाबला सकलस्त्राभ्यां पुनः ओम भर्भुवस्सवः पादजन्यापमलोके नमः। ओम कुञ्जकृण्य नमः। उदण्डाय नमः। वरदाय नमः। शतकाय नमः। खप्पराय नमः। ओम गर्भस्व द्वादशक्तेभ्यो नमः। सकाहुरुभ्यो नमः। ओम भगवाय नमः। हराय नमः। अष्टवसुभ्यो नमः। वज्रस्ताय नमः। वज्रस्तम्भे नमः। संरक्षणाय नमः। सर्वस्वनुताय नमः। आश्वस्तप्रदाय नमः। समस्तवाय नमः। कुबेराय नमः। नमो नमः। ओम भगवस्वामिष्ट सिद्धिमे देव शरणा गतपालिके भगजा समर्पये तुभ्यं समस्तावरणात् नमः। पक्वफल समन्वित आमन्यभूत संयुक्त गुहान परमेश्वर नमः। ओम पुनराचमनीयमते पुनर्नमः। ईश्वरमिते लक्ष्मी समायुक्त गृहाण परमेश्वर पुनः। ओम पुगी फललवङ्गं च इलादि चूर्ण संयुक्त ताम्बूलं गुरता देव गृहाण परमेश्वर। ओम नमो विष्णवे सुरपते महाबलाय स्वाहा। स्वताम्बूल कृष्ण कालिकर्ता महाकर्ता महाकालकर्ता जगद्देवी मत्स्य भीम पूर्वक्ता भक्तावरे नारायण ऋषिकेश गोविंद गरुड गोकुळेश महात्मा सर्वरे गुणाधो कमला मुकुणाक्ष पुण्डरीक्ष्यो प्रवाहनः। स्वाहाय नमः। ओम अम्बे अम्बिके अम्बालिके स्वाहाय नमः। दुर्वासा गोकुलो नमो गोस्वामी मुकुल गोवर्धन हरपद नन्दाय मुकुल नमः। सर्वमङ्गल दाता च सर्वकमलवद आदिकर्ता वार्ता सर्वथा स्वाहाय नमः विष्णवे। ओम नमः विष्णवे सुरपते महाबलाय स्वाहाय नमः विष्णवे। ओम नमः विष्णवे सुरपते महाबलाय स्वाहाय नमः विष्णवे। नमः विष्णवे सुरपते महाबलाय स्वाहाय नमः विष्णवे। नमः महाबलाय स्वाहाय नमः विष्णवे। नमः विष्णवे सुरपते महाबलाय स्वाहाय नमः विष्णवे। नमः विष्णवे सुरपते महाबलाय स्वाहाय नमः विष्णवे। नमः विष्णवे सुरपते महाबलाय स्वाहाय नमः विष्णवे। आसनं स्वाहा वातावरणं स्वाहा वादियो स्वाहा गन्धं स्वाहा पुष्पं स्वाहा धूपं स्वाहा दीपं स्वाहा आज्यदाय नैवेद्यो स्वाहा। ओम क्रीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा। राधिका क्रीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहाय। जे हातदुखाते गोविंदाय गोपीजनवल्लभाय स्वाहा इदं गोपाल। ओम अश्वत्थामा बलिव्यासो हनुमान दयोवीरा कृपा कुशलावतैः ମୁଁ କରୁଛି ବାବା, ତମେ ରଖିଦିଅ। କୃଷ୍ଣ ଦେବାନା ବିଷ୍ଣୁ ଦିବାନ ପ୍ରାଣା ସୁଖಂ ଭବ ଆୟୁଷୋ ବର୍ଚସ୍ୱ ରାୟସ ସମନ୍ବିତಂ ଦୀର୍ଘାୟୁତ୍ୱାୟ ବଳାୟ ବର୍ଚସେ ସର୍ବବ୍ୟାଧି ବିଷ୍ଣୁ ପାଦୁକା କୃତ୍वा ଶିରସା ଧାରୟାମି। ଟିକେ ନେଇକି ଦେଇଦିଏ। ଓମ୍ ଆୟୁଷ୍ମାନ ଗଣେ ଭୂତପତିକ ଭଟ୍ୟ ନିରେଧି ଭବିତାରୁ ଧୀମା ରକ୍ଷନ୍ତୁ ସ୍ୱାହା। ଓମ୍ ଆୟୁଷ୍ମାନ ଗଣେ ଭୂତ ଭୂତାରୁ ଧୀମା ରକ୍ଷନ୍ତୁ ସ୍ୱାହା। ହଁ, ମାଉସୀ ଡାକି କହିଦେବ। ମାମୁଁ ତ ଏଭଳିଆ ନାଇଁ ନାଇଁ। ବାସ୍, ନିଦ ଲାଗୁଛି ଆଉ। ଶଳା। ମାମୁଁଙ୍କୁ ଦିଅ। ହଁ। ଦେଖିଦେଲା ଦେ। ଦେ। ଦେ ବା। ଦେଖିବା। ଲିଲିଆ। ଦେ। ଓମ୍ ଆୟୁଷ୍ମାନ ଗଣେ କାଠ ଖାଇସାରିଲା ପରେ। ହଁ, ସେ ବହୁତ ଗରମ। ବାସ୍। କଣ ଖାଉଛି? କଣ ଖାଉଛି? ମାଗିବି ସବୁ ଦେନା ବାବା। କଣ ଖିଆ ହଉଛି? ନଷ୍ଟ ହବ। ଆୟୁଷ୍ମାନ ଗଣେ ଭୂତୋପରିକି ମବିତାନୁ ଦିମାରକ୍ଷନ୍ତୁ ସ୍ୱାହା। ଆଜି ତ ଭାତ ଖାଇବୁ। ଆଉ ମତେ ବେଶୀ ଅରୁଆ ଦେବ, ଆଉ ଅରୁଆ ବେଶୀ ଦେବ। ଫାଷ୍ଟ ଖାଉଛି ନା, ଅରୁଆ ବେଶୀ ଦେବ। ସେ ମିଠା ଲାଗୁଛି ବୋଲି ଖାଉଛି। ହଁ। ଟିକେ। ଖାଉ, ଭଲ ଯାହା ଖାଉଛି ଖାଉଛି। ମିଠା ପ୍ରିୟ ଭାରି। ଡାକ୍ତର ସେ ଏସି ନେଇ ତା ଜେସସ୍ କାଢିଦେଲେ।